ओं श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं वटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्द्वेष्टिचतुष्कषष्ट्यमकं वीरावली पञ्चकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरुर्मण्डलम्। भवता तत्र वाट्सएप मध्ये फाइल प्राप्तं मालिनी वार्तिकं मालिनी विजय वार्तिकं प्राप्तं। वाट्सएप मध्ये वर्तते। ओं नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। एतावता ह्यः आत्मनः सर्वज्ञत्वं क्रियात्मकत्वं कालेन बौधात्मनः संकोचः कथं न भवति इत्यस्य समाधानं कृतम् आसीत्। असिद्धौ च प्रकाशस्य कोऽहं किं तं तमोऽपि किम् अज तत्र तमस्य प्रकाशस्य अभावरूपत्वम् इत्यपि खण्डितम्। तमसः तस्मात् सिद्धे प्रकाशेऽस्मिन् या प्रकाशविकल्पनाः तस्मात् ताः सर्वसंभुक्त योषिच्चारित्रपालनाः। यस्मिन् याः प्रकाशविकल्पना भवति सिद्धे प्रकाशे अत्र प्रकाशन स्वप्रकाशात्मने परमशिवे सिद्धे प्रकाशे या प्रकाशविकल्पना प्रकाशान्तराणां या विकल्पना भवति तस्मात् ता सर्वसंभुक्तयोषिच्चारित्रपालनाः। अस्य साधयितुं या युक्तयः दीयन्ते युक्तिः सा सर्वसंभुक्तयोषिच्चारित्रपालना। यदा काचित् पुष्चली सर्वेभ्यः भुक्ता स्वचरित्रं पालयेत इतिवत् तत्र तस्मात् असद्धौ च प्रकाशस्य कोऽहं किं त्वं तमोऽपि किं न किञ्चिदपि वा किं स्यात् तूष्णीं स्यादपि वा कथं प्रकाशस्य असिद्धौ अहं कः किं त्वं यत्किमपि प्रकाशेन भासते प्रकाशेन भासते न किञ्चिदपि वा किं स्यात् तूष्णीं स्यादपि वा कथं। ये प्रकाश इत्यस्य ख्यातिः अख्यातिः यदि वा ख्यातिरेवावशिष्यते सः सद्भावविशेषः गगनकुसुमात् भवति कुसुमस्य इत्यादि बहुभिः तन्त्रान्तरेभ्यः प्रकाशस्य सर्वात्मकत्वं सर्वावभासकत्वं च साधितम्। तस्मात् प्रकाशतादात्म्य लब्धभैरवभागिनां भावानाम् अपि कालोऽयं न किञ्चित् कर्तुमर्हति। पुरा वादिना आशङ्कितं यत् प्रकाशे कालसङ्कोचः कथं प्रसक्तः। भाष्ये कालसङ्कोचः कुतस्मात् आगतः तत् इदानीं पुनः तस्य समाधानपूर्वकम् इदानीं तस्य संक्षेपः क्रियते। तस्मात् प्रकाशतादात्म्यलब्धभैरवभागिनां ये प्रकाशेन तादात्म्यापन्नाः भैरवभावं प्राप्ताः तेषां भावानामपि कालोऽयं तेषां भावानामपि यः कालः अयं कालः न किञ्चित् कर्तुमर्हति अर्थात् संकोचाय भवितुं न शक्नोति। हन्त तर्हि कथंकारं तदित्यादि वचः क्रमः श्रूयताम् उक्तमप्येतत् पुनर्निर्भज्य भण्यते। तो हन्ता तर्हि कथंकारं तद इत्यादि वचः क्रमः तदित्यादि वचः क्रमः कथं वाचां क्रमः
तद इत्यादि वाचां क्रमः ये पुरा कश्चित् आसीत् पुनरवलोकनीयः। भवताम् अत्र अनुवादः तु नास्ति, अस्ति वा? न नास्ति। तस्मात् प्रकाशतादाच ये श्रूयेत यः प्रकाशः सैव अयं प्रतिभाति तथा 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 नैव चान्यस्य कस्यापि स तु भाति केवलं तदादिक्रमः यद्भवति तद इत्यादि वचक्रमः तत् कथं भवति तत् प्रोक्तं यत् तत् प्रकाशे न भवति। प्रकाशे नैव चान्यस्य कस्यापि स तु भाति एव केवलं प्रकाशस्य केवलं स्वसंविदाकारतया भासनम् एव तावत् भवति। स एव परमोदारः सर्वस्यैवाभासकः स्वपरावभासकत्वं यथा शब्दस्य शक्तिः वैयाकरणाः हरिहर्तृ प्रकृतिकाः शब्दस्य तैजस शक्तिवत् शब्दस्य स्वपरार्थावभासकत्वं यथा स्वीकुर्वन्ति तद्वत् इह प्रकाशस्य स्वभासकत्वं भाति एव आत्मनः और सर्वस्य अवभासकत्वं प्रकाशस्य भवति। स्वतंत्र इति तस्य इच्छा शक्तिः स्वातंत्र्य संगीता स च स्वात्मनि विश्रान्तः तदन्याभावयोगतः स्वात्मविश्रान्तिरेव एष देवस्य आनन्द उच्यते। इदानीं प्रकाश एव तस्य या इच्छा शक्तिः स्वतंत्र रूपिणी इच्छा शक्तिः स्वातंत्र्य शक्तिः स च स्वात्मनि विश्रान्तः तदन्याभावयोगतः। तस्य इच्छाशक्ति इदानीं सः स्वात्मनि विश्रान्तः तदानीं सः अन्याभाव तत्र अन्यस्य अभाव इति अविनाभावः अन्याभावः अविनाभाव एव तावत् भवति। सामरस्य तेन प्रकाशेन आनन्दाख्या शक्तिः इदानीं प्रकाशः स्वात्मनि विश्रान्तः तदानीं सा इच्छाशक्तिः स्वातन्त्र्यशक्तिः किं भवति तदानीं सा आनंद इति नामधेया भवति। स्वात्मनि आत्मविश्रान्तिरेव एषा देवस्य आनंद उच्यते। विश्रांति अवस्थायां शिवेन विना भावभूता शक्तिः आनंद इति उच्यते। स्वातंत्र्य महिमा वास्य स्वरूपात् अपृथक् स्थितिः स्वप्रकाशे निजे धाम्नि भासयेत् भाव विभ्रमान्। अस्य स्वातंत्र्य महिमा स्वरूपाद पृथक् स्वातंत्र्य महिमा अस्य किं भवति यत् स्वात्म विश्रांति ही अस्य स्वातंत्र्यम् सा एव स्वातंत्र्य शक्तिः देवस्य आनन्दो। इदानीं विश्रामः स्वमहिम्नि स्वात्मनि विश्रान्तः तदानीं तद् अन्य अभाव योगतः अन्यस्य यः अभावः तस्य योगेन योगात् सा स्वात्मविश्रान्तिरेव अस्य देवस्य आनन्द इच्यते। यदा उपनिषदाः यथा कथयन्ति आत्मरतिः आत्मक्रीडाः आत्ममिथुनः इत्यादिवत्। स्वातंत्र्य महिमा वास्य स्वरूपाद पृथक् स्थितिः स्वप्रकाशे निजे धाम्नि भासयेत् भाव विभ्रमान्। स्वमहिमा अस्य अस्वरूपाद या अपृथक् स्थितिः यत् स्वरूपात् अपृथक् स्थितिः एकाकारतामापन्नः निजे स्वप्रकाशे धाम्नि भाव विभ्रमान् भासयति। येषां भाव विभ्रमान् इति शक्तितत्त्वम् आरभ्य पृथिव्यन्तं यद्वा षडध्वजातं तत् सर्वान् भासयति। भासना च क्रिया शक्तिरिति शास्त्रेषु कथ्यते। अत्र भासना अन्यत्र भासना भा दीप्तौ इत्यस्य ज्ञानशक्ति इति स्थाने अत्र त्रिकशास्त्रे भासनानां क्रियाशक्ति इति प्रोक्तम्। यया विचित्रतत्त्वादिकलना प्रविभज्यते तत्त्वादि विचित्रकलना यया क्रियाशक्त्या प्रविभज्यते भिन्नतया प्रतिभाति तस्य नाम भासना। भासनान् अवभाते च कथं नाम प्रकल्पते तदस्यान्तस्थितं भानं ज्ञानशक्तिरहं स्मृता। अनवभाते भासनानां कथं नाम प्रकल्पते तदस्य
परमेश्वरस्य प्रकाशरूपस्य परमेश्वरस्य अन्तःस्थितं भानं तत् तस्य कल्पना न कथं नाम प्रकल्पते। तस्य अन्तःस्थितं भानं ज्ञानशक्तिरहं स्मृता, तस्य ज्ञानशक्तिः अन्तःस्थितं भानं भवति, तस्य भानस्य नाम एव ज्ञानशक्ति। एतावदस्य देवस्य यद्रूपं स्वात्ममात्रता, ये पुरा एव प्रोक्तं। क्षोभात् पूर्वं परमेश्वरे भगवती प्रकाशरूपे भगवती ज्ञानेच्छा क्रिया और चित्परा इत्यादीनाम् ऐकलोल्यं भवति। तत्कथं ये दरदर्शनादि उपायेभ्यः इदानीमपि ज्ञातुं शक्यते इति शिवदृष्टिकारः। दरदर्शनम् अतिक्रुद्धः प्रदृष्टो वा किं करोमि इति वा मृषन्, चर्मधातुत्सर्गे दरदर्शने द्रुतपाठे और अत्यधिक किं दरदर्शने अत्यधिक भीता त्रस्तः अवस्थायां ज्ञानेच्छा क्रिया इति तिस्रीणाम् ऐकलोल्यं हृदये भवति। तदैकलोल्यं प्रकाश विसर्गो सृक्षोन्मेषात् पूर्वं परमेश्वरे तद्वदेव भवति। एतावदस्य देवस्य यद्रूपं स्वात्ममात्रतः स उन्मेष इति प्रोक्तः पंचशक्तिस्ततो विभुः। पंचशक्तिमान् परमेश्वरः, परमेश्वरस्य यावत् स्वात्ममात्रतः यावदवस्थितिर्भवति, रूपं भवति, तस्य नाम उन्मेषः। स्पष्टं जातम्? नहीं? उन्मेषः दृक्शक्तिरेकशक्तिर्वा देवो वा केवल स्थितः शक्तिरेवात देवी सा च शास्त्ररूपे। दृक्शक्तिः ज्ञानेच्छा क्रिया, एकशक्तिः केवलं दृक्शक्तिः, दृक्क्रियावात् एकशक्तिर्वा देवो वा केवल स्थितः स्वशक्तीन् स्वात्मनि प्रविलाप्य केवल परमेश्वरः यः स्थितः शक्तिरेवात सा देवी सा च शास्त्रे रूप। शक्तिरेव त्रिशक्तिः और इदानीं ज्ञानेच्छा क्रिया इत्यादीनाम् ऐकलोल्यं भवति। एक शक्ति यद्वा केवलः शिवः शक्तिं स्वात्मनि प्रविलाप्य केवलः शिवः यद्वा शक्तिरेव तावत् उन्मेषादि व्यापारत्वात् शिवस्य किं प्रोक्तं विश्वस्य शक्तिः स्वतन्त्रा विश्वसिद्धि स्वातन्त्र्येण केवलं शक्तिरेव। अथ देवी सा च शास्त्रे निरूप्यते। सा एव देवी शास्त्रे निरूप्यते। अस्य मालिनी विजयवार्तिके मालिनी शास्त्रे मालिनी तंत्रस्य प्रतिपाद्या या देवी भवति सा एतावता मीमांसिता। वक्ष्यते च जगद्धातुः कथिते इत्यादितः परं सैका सत्यनेकत्वं वैगच्छति इति महेशिना। जगद्धातुः जगतः कर्ता यः धर्ता यः परमेश्वरः भवति इत्यादितः परं सा एका सति अनेकत्वं वैगच्छति इति महेशिना। महेशिना कथिता यद्वा महेशिना महेशी गच्छति इति महेशिना महाईशिना इति इत्यप्यस्य विच्छेदः शक्यते। सचायं निरभरानंद विश्रांत स्वात्म सुस्थितः सौंदर्यैः शब्दसंदर्भैर्भाष्यते भैरवादिभिः। सविधं दुर्गम वापि यद्यप्यस्य न वस्तुतः शब्दजातं भवेत् किंचित् अन्यत् अपि अथवा प्रभो तथा च भासयत्येव देव येष तथा तथा ततः तदनुसारेण सर्वोऽयं कल्पनाक्रमः। वस्य यत् परमेश्वरे प्रकाशात्मनि परमेश्वरे यद्वा तस्मिन् यत् तत्त्वादि कल्पना यद् भवति तत् कथं भवति। सर्वादौ सैका सति अनेकत्वं वै गच्छति। सा शक्तिः तावता या शक्तिः शास्त्रे निरूप्यते इति वचनेन या शक्तिः तावता मीमांसिता सा एव शक्तिः किं भवति एका सति अपि अनेकत्वं गच्छति। अनेकत्वं सा एव शक्ति एका सति भगवती परमार्थतोपि संदृश्यसे बहुविधा नर्तकी।
सचायं निर्भरानंद विश्रांति स्वात्म सुस्थितः सौदर्यैः शब्दसंदर्भैः भाष्यते भैरवादिभिः भैरवायामलादिभिः सा एव शक्तिः निर्भरानंद विश्रांतिः निर्भरा आनंद आनंदः विश्रांतिः स्वात्म सुस्थितः आत्मनि अवस्थितिः सौदर्यैः शब्द संदर्भे सौदराः सौदर्यैः शब्द सौदर्यैः शब्द संदर्भ संदर्भ सा एका एव शक्तिः अनेकत्वं गता एभिः शब्द संदर्भैर्भाष्यते इति अस्य पदसंगतिः सविधं दूरगं वापि यद्यप्यस्य न वस्तुतः शब्दजातं भवेत् किंचित् अन्यद्यथवा प्रभो तो सविधं दूरगं ये शिवस्य सन्निकटं दूरस्थितम् इति अस्मिन् न भवति यतो हि देशकालकरणा तत्र नास्ति शब्दजातं भवेत् किंचित् अन्यद् अप्यथवा प्रभोः तथा च भासयत्येव देवयेष तथा तथा ततस्तदनुसारेण सर्वोऽयं कल्पनाक्रमः देवः एषः देवः यथा तथा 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 भासते तत्तद् रूपमापन्नः भासते इत्यादि एक एवायं प्रकाशः प्रविजृम्भते। ये तो अधीतमासीत् सर्वोऽयं कल्पनाक्रमः कल्पनाक्रमः धरण्याधिक्षित्यन्तं पृथिव्यादि शिवान्तं यः कल्पनाक्रमः तत्तत् भासानुसारेणैव सर्वं भवति न च तत्कल्पना मात्रं तथात्वेप्यतका क्षितिः का क्षतिः वा क्षितिः वा तथा क्षितिः तथा संकल्पतां देवो यद्वा कल्पयतां तथा न च तत्कल्पना मात्रं तथात्वेप्यतका क्षतिः ये क्षितिः इति स्थाने क्षतिः सुसंगतं प्रति यतो हि न च तत्कल्पना मात्रं कल्पना मात्रे कल्पना यद्भवति विकल्पादिकं तत्कल्पना मात्रं नास्ति कल्पना मात्रं भवति यथा कल्पना भवति संकल्प मनसः संकल्प विकल्पात्मकं यत् भवति साधारणे माया प्रमातु यत् कल्पना भवति जीवस्य तद्वदत्र कल्पना मात्रं नास्ति कथं नास्ति ईश्वरस्य अप्रतिहत अच्छा